नमस्सर्वेभ्यः। व्योमसंस्कृतपाठशालायाः लघुसिद्धान्तकौमुदी द्वितीयभागे द्वितीयाध्यायस्य 8मः पाठः। अद्य वयं सर्वादिगणस्य द्वितीयं तृतीयं च गणसूत्रं पश्यामः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। अस्माभिः सर्वादीनि सर्वनामानि इति सूत्रेण दत्तायाः सर्वनामसंज्ञायाः विषये अधीयमानमस्ति। तेन सूत्रेण सर्वादिगणे पठितानां 35 शब्दानां सर्वनामसंज्ञा दीयते। तत्र सर्वादीनाम् अदन्तशब्दानां रूपाणि अस्माभिः दृष्टानि, तत्र प्रयोगविशेषाः अपि ज्ञाताः। इदानीं गणे 3 गणसूत्राणि सन्ति, यैः अर्थविशेषे सर्वनामसंज्ञा दीयते। तदर्थमेव तत्र सूत्ररूपेण निवेशः। केवलं शब्दानाम् आवलिः दीयते चेत् कस्मिन् अर्थे सर्वनामसंज्ञा इति विशिष्य न ज्ञायते। अतः पाणिनिः व्यक्तं वदति। पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायां गणे पठिताः इत्यर्थः। तस्मिन् अर्थे व्यवस्था स्वाभिधेयापेक्षावधिनियमो व्यवस्था इति व्यवस्थायाः अर्थः ज्ञातः। तस्मिन् अर्थे संज्ञावाचकं नास्ति चेत् पूर्व पर अवर दक्षिण उत्तर अपर अधर इत्येते शब्दाः सर्वनामसंज्ञकाः भवन्ति इति प्रथमं गणसूत्रमासीत्। इदानीं द्वितीयं गणसूत्रं पश्यामः। स्वमज्ञातिधनाख्यायाम् इति सूत्रम्। स्वं स्व इति यः शब्दः सः सर्वनामसंज्ञकः भवति। कुत्र इति चेत् अज्ञातिधनाख्यायाम्। ज्ञाति धन इति अर्थद्वयम् उच्यते। तद्भिन्ने अर्थे अ इति अत्र नै तत्पुरुषसमासः। न ज्ञातिः न धनः अथवा न ज्ञाति धनाख्या। आख्या नाम अर्थः। ज्ञातिरूपः अर्थः धनरूपः अर्थः वा नास्ति चेत् स्वशब्दस्य सर्वनामसंज्ञा भवति। तत्र अमरकोशं पश्यामः चेत् इयं पङ्क्तिः अस्ति। स्वो ज्ञातावात्मनि स्वं त्रिष्वात्मीये स्वो स्त्रियां धने इति। स्वशब्दस्य 4 अर्थाः सन्ति। ज्ञातिः ज्ञातिः इत्युक्ते बन्धुः इत्यर्थः। आत्मा आत्मा वन्सेल्फ् इत्यर्थः। आत्मीयम् आत्मनः इदम् आत्मीयम् something which belongs to oneself इत्यर्थः। धनं वित्तम् इत्यर्थः। एवं 4 अर्थाः सन्ति स्वशब्दस्य। ज्ञातिः आत्मा आत्मीयम् धनम् इति। तत्र लिङ्गभेदः अपि अस्ति। अमरकोशे एव दीयते। स्वः ज्ञातौ आत्मनि। पुल्लिङ्गे यदा प्रयोगः क्रियते स्वः इति, ज्ञातिः इत्यर्थः आत्मा इत्यर्थः। एतयोः अर्थयोः पुल्लिङ्गे एव प्रयोगः भवति। स्वं त्रिषु आत्मीये। आत्मीयम् इति यदा अर्थः तदा लिङ्गत्रये अपि प्रयोगः सम्भवति। यतोहि तत् विशेषणं भवति। स्वः स्यूतः one's own bag, स्वाशाटिका one's own sari, swam griham one's own house. तत्र विशेषणत्वेन
प्रयोगः अस्ति तत्र लिङ्गत्रये अपि भवति। धनम् इत्यर्थे तु अस्त्रियां स्त्रीलिङ्गप्रयोगः नास्ति। पुल्लिङ्गे वा नपुंसकलिङ्गे वा स्वः स्वम् इति वदामः चेत् धनम् इत्यर्थः भवति। एवं च स्वशब्दस्य चत्वारः अर्थाः सन्ति। ज्ञातिः, आत्मा, आत्मीयं, धनम् इति। सूत्रेण किमुच्यते? अज्ञातिधनाख्यायाम्। ज्ञातिः इत्यस्मिन् अर्थे, धनम् इत्यस्मिन् अर्थे न भवति सर्वनामसंज्ञा। तर्हि कस्मिन् अर्थे भवति? आत्मा इत्यस्मिन् अर्थे, आत्मीयम् इति वा अर्थे स्वशब्दस्य सर्वादिगणे पाठः अस्ति, अतः सर्वनामसंज्ञा भवति इति तात्पर्यम्। ज्ञातिः बन्धुः इत्यर्थे सर्वनामसंज्ञा न भवति। तर्हि कथं प्रयोगः करणीयः? स्वानां परिचयं कारय। सो इंट्रोड्यूस योर रिलेटिव्स इत्यर्थे बन्धुवाचकत्वेन स्वशब्दस्य प्रयोगः चेत् सर्वनामसंज्ञा नास्ति, अतः स्वानां, यथा रामाणाम् एवं स्वानाम् इति प्रयोगः भवति। धनम् इत्यर्थे अपि सर्वनामसंज्ञा न भवति। स्वे प्रीतिः समेषां भवति। एव्रिबडी हैस् अटैचमेंट टुवर्ड्स वेल्थ। स्वे, अत्र स्व इत्यस्य धनम् इत्यर्थः सप्तमी एकवचनं रामे इतिवत् स्वे। सो स्वानां स्वे उभयत्रापि सर्वनामकार्यं न कृतमस्ति। Please remember, you cannot directly see the sarvanama samnya. You infer based on the karya. So if there is sudagama, if there is smin adesha, then we assume that there is sarvanama samnya. Yatra tu tat na kritamasti tatra sarvanama samnya nasti iti ऊहः कर्तुं शक्यते। ज्ञातिवाचकत्वे धनवाचकत्वे सर्वनामसंज्ञा न भवति। आत्मा इत्यर्थे सर्वनामसंज्ञा भवति। कथं प्रयोगः? स्वस्मिन् विश्वासः भवतु। Have confidence in yourself or oneself. So oneself, आत्मा, आत्मनि इत्यर्थे यदा प्रयोगः तदा सर्वनामसंज्ञा भवति। अतः स्मिन् आदेशः स्वस्मिन्। स्वे इत्यपि सप्तम्येकवचनं, स्वस्मिन् इत्यपि सप्तम्येकवचनं। कः भेदः? धनवाचकत्वे सर्वनामसंज्ञा नास्ति, आत्मवाचकत्वे सर्वनामसंज्ञा भवति। एवमेव आत्मीय इत्यर्थे अपि सर्वनामसंज्ञा भवति। स्वेषां वस्तूनां रक्षणं करणीयम्। One must protect one's own belongings. तत्र स्वेषाम् इत्यस्य आत्मीयानाम् इत्यर्थः। तत्र सर्वनामसंज्ञा अस्ति इत्यतः सुडागमः कृतः अस्ति। किं तात्पर्यं तर्हि? स्वशब्दस्य अर्थचतुष्टयं प्रसिद्धमस्ति। ज्ञातिरूपे अर्थे धनरूपे अर्थे सर्वनामसंज्ञा न भवति। अज्ञातिधनाख्यायां तद्भिन्ने आत्मा आत्मीय इति अर्थद्वये सर्वनामसंज्ञा भवति सर्वादिगणे पाठात् इति अनेन गणसूत्रेण ज्ञायते। तृतीयं गणसूत्रमस्ति अन्तरं बहिर्योगोपसंव्यानयोः इति। समानरीत्या भवति अर्थविशेषे। अन्तर इति शब्दस्य सर्वनामसंज्ञा भवति। कस्मिन् अर्थे? अर्थद्वये भवति। बहिर्योग उपसंव्यानयोः। बहिर्योगः नाम बाह्यः, एक्स्टर्नल इत्यर्थे। अपि च उपसंव्यानम्। उपसंव्यानम् इत्युक्ते परिधानम्। तत्र शरीरे वस्त्राणि ध्रियन्ते, तत्र कदाचित् मल्टिपल लेयर्स भवति। अन्तः एकं वस्त्रं धीयते, तदुपरि अन्यद् वस्त्रं भवति। शैत्यमस्ति चेत् तदुपरि इतोपि एकं भवति।
तत्र अन्तः साक्षात् शरीरं यत् आवृणोति तत् परिधानम्. So the inner layer of cloth which is in direct contact with body is called paridhana or upasamvyana. So that cloth, that layer of cloth. So etayoho dvayoho arthayoho antara shabdasya sarvanama samnya bhavati. Antara shabdaha nanarthakah. It has a large number of meanings. Tatra amarakosham pashyamah chet antaram avakasha avadhi paridhana antardhi bheda tadarthye chhidra atmiya vina bahir avasara madhye antaratmani cha. Etavantaha arthaha santi antara shabdasya eteshu artheshu arthadvaye बहिः बहिर्योगः इत्यस्मिन् अर्थे परिधानम् इत्यस्मिन् च अर्थे अन्तरशब्दस्य सर्वनामसंज्ञा भवति अनेन गणसूत्रेण. नगरात् अन्तरस्मिन् कुड्ये वसति योगी. अत्र कः अर्थः अन्तरशब्दस्य? बहिर्भूतं बाह्यं. So he lives in a hut which is external to the city. तत्र बहिर्योगः अस्ति इत्यतः अन्तरस्मिन् सर्वनामसंज्ञा अस्ति, स्मिन् आदेशः कृतः. एवमेव इमे अन्तरे शाटकाः. So these are inner layer of cloths. So these cloths are meant to be worn as the paridhana, that is upasamvyana, the direct on the body. Like we have the cloths which are specifically meant not for as external layer but as internal layer. Tatra antare sarvah sarvau sarve antaraha antarau antare iti prathama bahuvachanantam jasaha shi adeshah kritah. Bahiryoge upasamvyane cha antarashabdasya sarvanamasamnya bhavati. Anyeshu artheshu sarvanamasanya na bhavati. Yatohi gane pathah nasti. So what these Gana Sutras mean is, these words Purva Paravara Dakshinottara Paradharani Vyavasthayam Asamnyayam Swamagyati Dhanakhyayam Antaram Bahiryogopasamvyanayoh. Tra Nava Shabdaha ye nirdishtaha te Vishishteshu Artheshu Gane Antarbhavanti. अन्येषु अर्थेषु गणे नान्तर्भवन्ति. यदा गणे अन्तर्भावः अस्ति तदा सर्वनामसंज्ञा भवति, तत्प्रयुक्तानि कार्याणि भवन्ति. गणे न सन्ति चेत् सर्वनामसंज्ञा न भवति, तत्प्रयुक्तानि कार्याण्यपि न भवन्ति इत्यर्थः. स्वम् अज्ञातिधनाख्यायाम् इति द्वितीयं गणसूत्रम् अद्य दृष्टम्. स्वशब्दस्य ज्ञाति धन भिन्ने अर्थे अर्थात आत्मार्थे आत्मीयार्थे च सर्वनामसंज्ञा भवति. अन्तरं बहिर्योगोपसंव्यानयोः इति गणसूत्रेण अन्तरशब्दस्य बाह्ये परिधानीये च अर्थे सर्वनामसंज्ञा भवति. अग्रिमपाठे वयम् एतेषां नवशब्दानां पूर्वपरावर इति सप्त स्व अन्तर एतेषां शब्दानां रूपेषु कः विशेषः इति पश्यामः. येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः. वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं. नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्.